जटाटवी गलज्जल प्रवाह पावितस्थले गलेवलम्ब्य लम्बिताम्बुजङ्गतुङ्गमालिका मड्डमड्डमड्डमन्निनाद वड्डमर्वयं चकार चण्ड ताण्डवं तनेतु नः शिव शिवम्। जटाकटाः सम्भ्रमं रमन्निलिम्प्य निर्झरी विलोलवीच वल्लरी विराजमान मूर्धनि तगत्तगत्तगज्ज्वलल्ललाट पाट पावके किशोर चन्द्रशेखरे ऋतः प्रतिक्षणं ममम्। राधरेन्द्र नन्दिनी विलास बन्धु बन्धुर सुरद्दिगन्त सन्तति प्रमोदमान मानसे कटाक्ष धोरिणी निरुद्ध दुर्धरापदी क्वचिद् तम्बरे मनो विनोदमेतु वस्तुनि। लताभुजङ्ग पिङ्गलस्फुरत्फणामणिप्रभा दम्ब कुङ्कुमद्रवत्र लिप्त दिग्वधूमुखे सिन्दुरस्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरी। ॐ नमः शिवाय। सहस्रलोचन प्रभृत्य शेषलेख शेखर रसून धूलि धोरणि विदूसराङ्घ्रिपीठभुजङ्ग राजमालया निबद्ध जाट जूटक प्रियैचराय जायतं चकोर बन्धु शेखरः। ललाट चत्वरज्ज्वलद्धनञ्जय स्फुलिङ्गभा पीत पञ्चसायकं नमन्निलिम्पनायकं मामयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। भाल पट्टिका धगत् धगत् धगज्ज्वल धनञ्जयाहुति कृता प्रचण्ड पञ्चसायके राधरेन्द्र नन्दिनी कुचाग्र चित्रपत्रक प्रकल्पनैक शिल्पिनी त्रिलोचने रतिर्ममम्। नवीन मेघमण्डली निरुद्ध दुर्धरस्फुरत् कुनिशीतिनीतमः प्रबन्ध बद्ध कन्धरः लिम्प निर्झरीधरस्तनेतु कीर्ति सिन्धुरः कलानिधान बन्धुरः श्रियं जगद्धुरन्धरः धर। प्रफुल्ल नील पङ्कज प्रपञ्च कालिम प्रभा वलम्बि कण्ठ कन्दली रुचि प्रबद्ध कन्दरं मरच्छदं पुरच्छदं भवच्छदं अखच्छदं गजच्छदां कजच्छदं तमन्त कच्छदं भजे। अथर्व सर्व मंगला कला कदम्ब मंजरी रस प्रवाह माधुरी विजम्भणा मधुवृतं मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजो। जयत्वद प्रविभ्रम भ्रमद्भुजङ्गमश्रवस्विनीर्गमत्क्रमस्फुरकराल भाल हव्यवाह निद्ध निद्धवन् मृदङ्ग तुङ्ग मङ्गल ध्वनिक्रम प्रवर्तति प्रचण्ड ताण्डव शिवः शिवम्। स्पृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्त्रजो वरिष्ठरत्नलोष्ठयो वृद्धिपक्ष पक्षयो कृष्णारविन्द चक्षुषो प्रजामही महेन्द्रयो समं प्रवर्तयन् मनः कदा सदा शिवं भजो। कदा निलिम्प निर्झरी निकुञ्ज कोटरे वसन् मुक्त दुर्मतिः सदा शिरः वहन् मुत्तलोल लोचनो ललाम भाल लग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम्। इदं हि नित्यमेव मुक्त उत्तमोत्तमं स्तवं पठन् स्मरन् भ्रमन्नरो विशुद्धिमोति सन्ततं हरे गुरो सुभक्तिमाश्रियाति नान्यथा गतिं विमोहिनं हि देहिनां शङ्करस्य चिन्तनं शङ्करस्य चिन्तनं शङ्करस्य चिन्तनम्। सदा शिवं भजाम्यहं सदा शिवं भजाम्यहम्। जटाटवी गलज्जल प्रवाह पावितस्थले गलेवलम्ब्य लम्बिताम्बुजङ्गतुङ्गमालिका मड्डमड्डमड्डमन्निनादवड्डमर्वयं चकार चण्ड ताण्डवं तनेतु नः शिव शिवम्। जटाकटाः सम्भ्रमं रमन्निलिम्प्य निर्झरी विलोलवीच वल्लरी विराजमान मूर्धनि धगद्धगद्धगज्ज्वलल्ललाट पाट पावके किशोर चन्द्रशेखरे ऋतः प्रतिक्षणं ममम्। राधरेन्द्र नन्दिनी विलास बन्धु बन्धुर सुरद्दिगन्त सन्तति प्रमोदमान मानसे कटाक्ष धोरिणी निरुद्ध दुर्धरापदी क्वचिद् तम्बरे मनो विनोदमेतु वस्तुनि। लताभुजङ्ग पिङ्गलस्फुरत्फणामणिप्रभा कम्ब कुङ्कुमद्रवत्र लिप्त दिग्वधूमुखे सिन्दुरस्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूत भर्तरी। ॐ नमः शिवाय। सहस्रलोचन प्रभृत शेषलेख शेखर प्रसून धूलि धोरणि विधूसराङ्घ्रिपीठभू जङ्गराजमालया निबद्ध जाट दूटक प्रियैचराय जायतं चकोर बन्धु शेखरः। ललाट चत्वरज्ज्वलद्धनञ्जय स्फुलिङ्गभा पीत पञ्चसायकं नमन्निलिम्पनायकं मामयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। कराल भाल पट्टिका धगत् धगत् धगज्ज्वल धनञ्जयाहुति कृता प्रचण्ड पञ्चसायके राधरेन्द्र नन्दिनी कुचाग्र चित्र पत्रक प्रकल्पनैक शिल्पिनी त्रिलोचने रतिर्ममम्। नवीन मेघ मण्डली निरुद्ध दुर्धरस्फुरत् भूनिशीतिनीतम प्रबन्ध बद्ध कन्धरः लिम्प निर्झरी धरस्तनेतु कीर्ति सिन्धुरः निधान बन्धुरः श्रियं जगद्धुरं धरः धर। प्रफुल्ल नील पङ्कज प्रपञ्च कालिम प्रभावलम्बि कण्ठ कन्दली रुचि प्रबद्ध कन्दरं मरच्छदं पुरच्छदं भवच्छदं अखच्छदं गजच्छदां कजच्छदं नमन्त कच्छदं भजे। अथर्व सर्व मंगला कला कदम्ब मंजरी रस प्रवाह माधुरी विजम्भणा मधुवृतं मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजो। जयत्वद प्रविभ्रम भ्रमद्भुजङ्गमश्रवस्विनीर्गमत्क्रमस्फुरत्कराल भाल हव्यवा मिद्ध मिद्ध मिद्वन् मृदङ्ग तुङ्ग मङ्गल ध्वनिक्रम प्रवर्तति प्रचण्ड ताण्डव शिवः शिवम्। स्पृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्त्रजो वरिष्ठरत्नलोष्ठयो वृद्धि पक्ष पक्षयो कृष्णारविन्द चक्षुषो प्रजामही महेन्द्रयो समं प्रवर्तयन् मनः कदा सदा शिवं भजो। कदा निलिम्प निर्झरी निकुञ्ज कोटरे वसन् मुक्त दुर्मतिः सदा समञ्जलिं वहन् मुत्तलोल लोचनो ललाम भाल लग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम्। इदं हि नित्यमेव मुक्त उत्तमोत्तमं स्तवं पठन् स्मरन् भ्रमन्नरो विशुद्धिमोति सन्ततं हरे गुरो सुभक्तिमाशु नान्यथा गतिं विमोहिनं हि देहिनां शङ्करस्य चिन्तनं शङ्करस्य चिन्तनं शङ्करस्य चिन्तनम्। सदाशिवं भजाम्यहं सदाशिवं भजाम्यहम्। ॐ नमः शिवाय। जटाटवी गलज्जल प्रवाह पावितस्थले गलेवलम्ब्य लम्बिताम्बुजङ्गतुङ्गमालिका मड्डमड्डमड्डमन्निनाद वड्डमर्वयं चकार चण्ड ताण्डवं तनेतु नः शिव शिवम्। जटाकटाः सम्भ्रमं रमन्निलिम्प्य निर्झरी विलोलवीच वल्लरी विराजमान मूर्धनि गद्गद्गज्ज्वलल्ललाट पाट पावके किशोर चन्द्रशेखरे ऋतः प्रतिक्षणं मम। धराधरेन्द्र नन्दिनी विलास बन्धु बन्धुर सुरद्दिगन्त सन्तति प्रमोदमान मानसे कटाक्ष धोरिणी निरुद्ध दुर्धरापदी क्वचिद् तम्बरे मनो विनोदमेतु वस्तुनि। लताभुजङ्ग पिङ्गलस्फुरत्फणामणिप्रभा कदम्ब कुङ्कुमद्रवत्र लिप्त दिग्वधूमुखे सिन्दुरस्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूत भर्तरी। ॐ नमः शिवाय। सहस्रलोचन प्रभृत्य शेषलेख शेखर प्रसून धूलि धोरिणी विदूसराङ्घ्रि पीठ भुजङ्गराजमालया निबद्ध जाट जूटक प्रियैचराय जायतं चकोर बन्धु शेखरः। ललाट चत्वरज्ज्वलद्धनञ्जय स्फुलिङ्गभा पीत पञ्चसायकं नमन्निलिम्पनायकं मयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। कराल पट्टिका धगद्धगद्धगज्ज्वल धनञ्जयाहुति कृता प्रचण्ड पञ्चसायके राधरेन्द्र नन्दिनी कुचाग्र चित्रपत्रक कल्पनैक शिल्पिनी त्रिलोचने रतिर्ममम्। नवीन मेघ मण्डली निरुद्ध दुर्धरस्फुरत् निशीतिनीतम प्रबन्ध बद्ध कन्धरः लिम्प निर्झरी धरस्तनेतु कीर्ति सिन्धुरः निधान बन्धुरः श्रियं जगद्धुरं धरः धर। प्रफुल्ल नील पङ्कज प्रपञ्च कालिम प्रभा वलम्बि कण्ठ कन्दली रुचि प्रबद्ध कन्दरं मरच्छदं पुरच्छदं भवच्छदं अखच्छदं गजच्छदां कजच्छदं तमन्त कच्छदं भजे। अथर्व सर्व मङ्गला कला कदम्ब मञ्जरी रस प्रवाह माधुरी विजम्भणा मधुवृतं मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजो। जयत्वद प्रविभ्रम भ्रमद्भुजङ्गमश्रवस्विनीर्गमत्क्रमस्फुर कराल भाल हव्यवाणिद्ध निद्ध निद्धवन् मृदङ्ग तुङ्ग मङ्गल ध्वनिक्रम प्रवर्तति प्रचण्ड ताण्डव शिवः शिवम्। स्पृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्त्रजो वरिष्ठरत्नलोष्ठयो हृदि पक्ष पक्षयो कृष्णारविन्द चक्षुषो प्रजामही महेन्द्रयो समं प्रवर्तयन् मनः कदा सदा शिवं भजो। कदा निलिम्प निर्झरी निकुञ्ज कोटरे वसन् मुक्त दुर्मतिः सदा शिरस्तमञ्जलिं वहन् मुत्तलोल लोचनो ललाम भाल लग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम्। इदं हि नित्यमेव मुक्त उत्तमोत्तमं स्तवं पठन् स्मरन् भ्रमन्नरो विशुद्धिमोति सन्ततं हरे गुरो सुभक्तिमाश्रियाति नान्यथा गतिं विमोहिनं हि देहिनां शङ्करस्य चिन्तनं शङ्करस्य चिन्तनं शङ्करस्य चिन्तनम्। सदाशिवं भजाम्यहं सदाशिवं भजाम्यहम्। जटाटवी गलज्जल प्रवाह पावितस्थले गलेवलम्ब्य लम्बिताम्बुजङ्गतुङ्गमालिका मड्डमड्डमड्डमन्निनाद वड्डमर्वयं चकार चण्ड ताण्डवं तनेतु नः शिव शिवम्। जटाकटाः सम्भ्रमं रमन्निलिम्प्य निर्झरी विलोलवीच वल्लरी विराजमान मूर्धनि धगद्धगद्धगज्ज्वलल्ललाट पाट पावके किशोर चन्द्रशेखरे ऋतः प्रतिक्षणं ममम्। राधरेन्द्र नन्दिनी विलास बन्धु बन्धुरस रद्दिगन्त सन्तति प्रमोदमान मानसे कटाक्ष धोरणी निरुद्ध दुर्धरापदी क्वचिद् मनो विनोदमेतु वस्तुनि। लताभुजङ्ग पिङ्गलस्फुरत्फणामणिप्रभा कदम्ब कुङ्कुमद्रवत्र लिप्त दिग्वधूमुखे सिन्दुरस्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरी। ॐ नमः शिवाय। सहस्रलोचन प्रभृत शेषलेख शेखर प्रसून धूलि धोरणि विदूसराङ्घ्रिपीठभू जङ्गराजमालया निबद्ध जाट दूटक प्रियैचराय जायतं चकोर बन्धु शेखरः। ललाट चत्वरज्ज्वलद्धनञ्जय स्फुलिङ्गभा पीत पञ्चसायकं नमन्निलिम्पनायकं मामयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। कराल पट्टिका धगद्धगद्धगज्ज्वल धनञ्जयाहुति कृता प्रचण्ड पञ्चसायके राधरेन्द्र नन्दिनी कुचाग्र चित्रपत्रक प्रकल्पनैक शिल्पिनी त्रिलोचने रतिर्ममम्। नवीन मेघमण्डली निरुद्ध दुर्धरस्फुरत् निशीतिनीतमः प्रबन्धबद्ध कन्धरः विलिम्प निर्झरी धरस्तनेतु कीर्ति सिन्धुरः कलानिधान बन्धुरः श्रियं जगद्धुरं धरः धर। प्रफुल्ल नील पंकज प्रपंच कालिम प्रभावलम्बि कंठ कंदली रुचि प्रबद्ध कंदरम मरच्छदं पुरच्छदं भवच्छदं अखच्छदं गजच्छदां कजच्छदं नमन्त कच्छदं भजे। अथर्व सर्व मंगला कला कदम्ब मंजरी रस प्रवाह माधुरी विजम्भणा मधुरतम मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजो। जयत्वद प्रविभ्रम भ्रमद्भुजङ्गमश्रवस्विनीर्गमत्क्रमस्फुरत्कराल भाल हव्यवामिद्धिमिद्धिमिद्धवन् मृदङ्ग तुङ्ग मङ्गल ध्वनिक्रम प्रवर्तति प्रचण्ड ताण्डव शिवः शिवम्। स्पृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्त्रजो वरिष्ठरत्नलोष्ठयो वृत्तिपक्ष पक्षयो कृष्णारविन्द चक्षुषो प्रजामही महेन्द्रयो समं प्रवर्तयन् मनः कदा सदा शिवं भजो। कदा निलिम्प निर्झरी निकुञ्ज कोटरे वसन् मुक्त दुर्मतिः सदा शिरः समञ्जलिं वहन् मुत्तलोल लोचनो ललाम भाल लग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम्। इदं हि नित्यमेव मुक्त उत्तमोत्तमं स्तवं पठन् स्मरन् भ्रमन्नरो विशुद्धिमोति सन्ततं हरे गुरो सुभक्तिमाशु नान्यथा गतिं विमोहिनं हि देहिनां शङ्करस्य चिन्तनं शङ्करस्य चिन्तनं शङ्करस्य चिन्तनम्। सदाशिवं भजाम्यहं सदाशिवं भजाम्यहम्। ॐ नमः शिवाय। जटाटवी गलज्जल प्रवाह पावितस्थले गलेवलम्ब्य लम्बिताम्बुजङ्गतुङ्गमालिका डमड्डमड्डमड्डमन्निनाद वड्डमर्वयं चकार चण्ड ताण्डवं तनेतु नः शिव शिवम्। जटाकटाः सम्भ्रमं रमन्निलिम्प्य निर्झरी विलोलवीच वल्लरी विराजमान मूर्धनि गद्गद्गज्ज्वलल्ललाट पाट पावके किशोर चन्द्रशेखरे ऋतः प्रतिक्षणं मम। धराधरेन्द्र नन्दिनी विलास बन्धु बन्धुर सुरद्दिगन्त सन्तति प्रमोदमान मानसे कटाक्ष धोरिणी निरुद्ध दुर्धरापति क्वचिद् मनो विनोदमेतु वस्तुनि। लताभुजङ्ग पिङ्गलस्फुरत्फणामणिप्रभा दम्ब कुङ्कुमद्रवत्र लिप्त दिग्वधूमुखे सिन्दुरस्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूत भर्तरी। ॐ नमः शिवाय। सहस्रलोचन प्रभृत्य शेषलेख शेखर प्रसून धूलि धोरणि विधूसराङ्घ्रिपीठभू जङ्गराजमालया निबद्ध जाट जूटक प्रियैचराय जायतं चकोर बन्धु शेखरः। ललाट चत्वरज्ज्वलद्धनञ्जय स्फुलिङ्गभा पीत पञ्चसायकं नमन्निलिम्पनायकं मामयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। कराल पट्टिका धगद्धगद्धगज्ज्वल धनञ्जयाहुति कृता प्रचण्ड पञ्चसायके राधरेन्द्र नन्दिनी कुचाग्र चित्रपत्रक कल्पनैक शिल्पिनी त्रिलोचने रतिर्ममम्। नवीन मेघमण्डली निरुद्ध दुर्धरस्फुरत् मुकुनिशीतिनीतम प्रबन्ध बद्ध कन्धरः लिम्प निर्झरी धरस्तनेतु कीर्ति सिन्धुरः निधान बन्धुरः श्रियं जगद्धुरन्धरः धर। प्रफुल्ल नील पंकज प्रपंच कालिम प्रभावलम्बि कंठ कन्दली रुचि प्रबद्ध कन्दरं मरच्छदं पुरच्छदं भवच्छदं अखच्छदं गजच्छदां कजच्छदं तमन्त कच्छदं भजे। अथर्व सर्व मंगला कला कदम्ब मंजरी रस प्रवाह माधुरी विजम्भणा मधुवृतं मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजो। जयत्वद प्रविभ्रम भ्रमद्भुजङ्गमश्रवस्विनीर्गमत्क्रमस्फुरकराल भाल हव्यवामिद्धिमिद्धिमिद्धिवन् मृदङ्ग तुङ्ग मङ्गल ध्वनिक्रम प्रवर्तति प्रचण्ड ताण्डवः शिवः शिवम्। स्पृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्त्रजो वरिष्ठरत्नलोष्ठयो वृद्धिपक्षपक्षयो कृष्णारविन्द चक्षुषो रजामही महेन्द्रयो समं प्रवर्तयन् मनः सदा सदा शिवं भजो। कदा निलिम्प निर्झरी निकुञ्ज कोटरे वसन् विमुक्त दुर्मतिः सदा शिरस्तमञ्जलिं वहन् मुत्तलोललोचनो ललाम भाल लग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम्। इदं हि नित्यमेव मुक्त उत्तमोत्तमं स्तवं पठन् स्मरन् भ्रमन्नरो विशुद्धिमोति सन्ततं हरे गुरो सुभक्तिमाशु नान्यथा गतिं विमोहिनं हि देहिनां शङ्करस्य चिन्तनं शङ्करस्य चिन्तनं शङ्करस्य चिन्तनम्। सदाशिवं भजाम्यहं सदाशिवं भजाम्यहम्।